विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै ಶ್ರೀ ಗುರವೇ ನಮಃ. ಓಂ ಓಂ. ಇಲ್ಲಿ ಅತ್ರ आसीदिति किमर्थमुक्तम्? आसीत् शब्दस्य अर्थः अत्र वक्तव्यः. अग्रे शब्दस्य वक्तः अभूत्, अधुना आसीत् शब्दस्य अर्थः एवं किल. आसीदिति आत्मा वा इदमेक एव अग्र आसीत्. आसीदिति किमर्थमुच्यते? पूर्वम् आत्मा एकः एव आसीत् सृष्टेः पूर्वं. सृष्टेः पूर्वमित्युक्ते पूर्वत्वमिति कालगतसम्बन्धः. पूर्वत्वमिति कालगतसम्बन्धः. कालगतसम्बन्धश्चेत् सृष्ट्यपेक्षयैव पूर्वत्वं भवति. सृष्टि मीन्स् जगद्, जगदपेक्षयैव जगतः पूर्वत्वं भवति. वस्तुतः जगतः पूर्वं जगन्नास्त्येव. जगतः पूर्वं जगन्नास्ति. जगतः पूर्वं यदा जगन्नासीत् तदा पूर्वं कथं वक्तुं शक्यते? पूर्वशब्दोपि न युज्यते. पूर्वशब्दोपि न युज्यते. तदा किं तदा पूर्वमासीत् इत्युक्ते को अर्थः? सदा आसीत् इत्येव आपद्यते. सदा आसीत् इत्येव भवति. पूर्वमिति जगद् गृहीत्वा जगत् आदाय तदपेक्षया उच्यते. आदाय ಅಂದರೆ ಇಟ್ಕೊಂಡು, जगत् आदाय तदपेक्षया पूर्वत्वमुच्यते. किन्तु परमात्मा जगन्निरपेक्षस्तु स्वयं सिद्धः. अत एव परमात्मदृष्ट्या तु सदा अस्ति इत्येव वक्तव्यम्. अत एव आत्मा एक एव आसीत् इत्युक्ते सदा एक एव अस्ति इत्येव अर्थः. तत्र पृच्छते तर्हि इक अधुना व्यावहारिकदृष्ट्या उच्यते. व्यावहारिकदृष्ट्या इत्युक्ते जगदपेक्षया. जगद्दृष्ट्या उच्यते पूर्वन्नासीत् पूर्वम् आत्मा एक एव आसीत् इत्युक्ते तर्हि अधुना नासीत् किम्? परमात्मनः एकत्वं पूर्वमेव आसीत्. अधुना किम्? पूर्वं परमात्मा एक एव आसीत् इत्युक्ते अनन्तरकाले इत्युक्ते सृष्टिभूततया स्वयं परिवर्तितः किं परमात्मा? परमात्मा जगद्रूपेण परिवर्तते चेत् पूर्वम् एकविधः आसीत्, अधुना अन्यविधः अस्ति. पूर्वम् अन्यविधः, अधुना अन्यविधः. अनेन किम् आपद्यते? परमात्मनः परिणामित्वम् आपद्यते. परमात्मनः परिणामो भवति इति. किन्तु परिणामश्चेत् परमात्मनः नित्यत्वं न सिद्ध्यति, नित्यत्वं नश्यति. किन्तु परमात्मा स्वतः सिद्धः, नित्यः. परमात्मा अपरिणामी निर्विकारः इति शास्त्रं वदति. सर्वत्र निर्विकारः एव परमात्मा भवति. विकारशीलश्चेत् कालेन नश्यति. अत एव पूर्वमित्युक्ते स्वस्वरूपेण सदा इत्यर्थं. द्वितीयञ्च जगद्रूपेण जायते इत्युक्ते जगद्रूपेण न तु जायते, जगद्रूपेण दृश्यते इत्येव. जगद्रूपेण दृश्यते इति कुतः? पुनः जगदध्यारोप्यैव उच्यते. जगदध्यारोप्य जगद्दृष्ट्या इत्युक्तं जगत् कथम् आगतं? जगत् दृष्टे जगतः दृष्टिः कथमुत्पन्ना? जगदस्ति चेत् जगद्दृष्टिर्भवति. जगद्दृष्टिः कथमापन्नम्? अध्यारोपेणैव. अध्यारोप एव व्यावहारिकदृष्टिः. परमात्मदृष्ट्या स्वयं सिद्धः नित्यः परमात्मा भवति. पुनः जगद्दृष्ट्या इत्युक्ते अध्यारोपं. जगदध्यारोप्य जीवदृष्ट्या अध्यासस्य स्वाभाविकत्वात् अध्यासः स्वाभाविकः. अत एव जगद् अध्यारोपितजगद्दृष्ट्या उच्यते. स एव व्यावहारिकदृष्टिः नाम. सैव व्यावहारिकदृष्टिः इत्युक्ते नामरूपजगत् आदाय तद्दृष्ट्या उच्यते. अनध्यस्त अध्यासरहितम् इति अविद्यारहितं पारमार्थिकदृष्टिः. अविद्यारहिता पारमार्थिकदृष्टिः. आविद्यकदृष्टिः इति व्यावहारिकदृष्टिः.
आविद्यकदृष्टिरेव व्यावहारिकदृष्टिः, अविद्यारहितदृष्टिः पारमार्थिकदृष्टिः। अत एव परमात्मा एक एव आसीदिति पारमार्थिकदृष्ट्या उच्यते। ಈಗ ಜಗದ್ದೃಷ್ಟ್ಯಾ ವ್ಯಾವಹಾರಿಕದೃಷ್ಟ್ಯಾ ಉಚ್ಯತೆ। ಅತ ಏವ ಈಗ ಜಗದ್ದೃಷ್ಟ್ಯಾ ಇತ್ಯುಕ್ತೆ ವ್ಯಾವಹಾರಿಕದೃಷ್ಟಿಂ ಕೃತ್ವಾ ವ್ಯಾವಹಾರಿಕದೃಷ್ಟಿಂ ಗೃಹೀತ್ವಾ ತದ್ದೃಷ್ಟ್ಯಾ ಉಚ್ಯತೆ। प्रश्नः कः आसीत्? पूर्वं परमात्मा एक एव आसीदित्युक्ते आसीदिति किमर्थम् उक्तम्? अधुना नास्ति किम्? अधुना एक एव अद्वैतं नास्ति किम्? न, अधुनापि अद्वितीयमेव अस्ति। अधुनापि अद्वितीयम् इत्युक्ते को अर्थः? अधुनापि अद्वितीयः अस्ति इत्युक्ते को अर्थः? इति पूर्वं यथा अद्वितीयः आसीत् अधुनापि अद्वितीयः एव अस्ति इत्युक्ते पूर्वम् अधुना इति भेदः नास्ति इत्यर्थः। पूर्वम् अधुना इति पूर्व अनन्तर इति कालभेदो नास्ति। कालभेदो नास्ति इत्युक्ते कालः एव अध्यस्तः, कालरहितपरमात्मा सदा एकरूप एव अस्ति इति पारमार्थिकदृष्ट्या उच्यते। पारमार्थिकदृष्ट्या उच्यते। पारमार्थिकदृष्ट्या परमात्मा सदा एकरूप एव अस्ति, सदा निर्विकार एव अस्ति। अत एव तर्हि सदा निर्विकारः एव चेत् परमात्मदृष्ट्या सदा निर्विकारः अद्वितीयश्चेत् तर्हि जगन्नाम नास्त्येव, जगद्रूपेण परिणामः नास्त्येव। तथापि व्यावहारिकदृष्ट्या इत्युक्ते जगदङ्गीकृत्य उच्यते। जगदङ्गीकृत्य इत्युक्ते जगतः अङ्गीकारः कथम् अभूत्? अविद्याग्रहणेन। अविद्यां स्वीकृत्यैव अविद्यादृष्टिम् अङ्गीकृत्यैव जगदङ्गीकारः। अविद्यादृष्ट्यैव जगद्भाति, अविद्यादृष्ट्यैव जीवः, अविद्यादृष्ट्यैव जीवः, जीवस्यैव जगतः प्रतिभासः। जगत् प्रतीयते जीवदृष्ट्या। अत एव जीवजगद्दृष्टिं गृहीत्वा तद्दृष्ट्या उच्यते। तद्दृष्ट्या उच्यते। परिहारं पश्य, भाष्यं पश्य। उच्यते सत्यं यद्यपि इदानीं स एव एकः, इदानीमपि स एव एकः, इदानीमपि यद्यपि इत्युक्ते को अर्थः? पारमार्थिकदृष्ट्या। एतद् वाक्यं पूर्वमेव उक्तं मया, अल्वे? यद्यपि इत्युक्ते पारमार्थिकदृष्ट्या स एव एकः इत्युक्ते अधुनापि स एव एकः, अधुनापि अद्वितीयः इत्युक्ते को अर्थः? निर्विकारः इत्यर्थः। निर्विकारः इत्युक्ते जगत्सृष्टिर्नाभूत् इति। जगत्सृष्टिः नाभूतेव, जगद्दृष्टिः नाभूत्, जगद्दृष्टिर्नास्ति इत्युक्ते सृष्टिर्नास्ति, सृष्टिर्नास्ति जगद्दृष्टिर्नास्ति। जगत्सृष्टिः नास्ति, जगद्दृष्टिः नास्ति इत्युक्ते अविद्यादृष्टिर्नास्ति। अविद्यादृष्टिर्नास्ति इत्युक्ते पारमार्थिकदृष्ट्या परमात्मदृष्ट्या यदा पश्यति तदा पूर्वम् अनन्तरम् इति भेदो नास्ति, सदा द्वितीयं ब्रह्मैव। तद्दृष्ट्या इदानीमपि अद्वैत एव। अत्र पश्य, यद्यपि इत्युक्ते पारमार्थिकदृष्ट्या इदानीमपि अद्वैत एव। अस्य को अर्थः? परमात्मनि विकारो नास्ति। अनेन एतद्वयं सिद्ध्यति, परमात्मनः निर्विकारत्वं, जगतः अभावत्वम्, उभयमपि सिद्ध्यति। यद्यपि इदानीमपि स एव एकः, इदानीमपि स एव एकः इत्युक्ते पारमार्थिकदृष्ट्या पूर्वम् इदानीम् इति भेदो नास्ति, सदा एक एव, नित्यं परमात्मैव, अद्वितीयं ब्रह्मैव। तद्दृष्ट्या परमात्मा निर्विकारः, अद्वैतं तिष्ठति, जगन्नाम पृथक् नास्त्येव। जगद्रूपेण परिणते सति एवं वक्तुं शक्यते, पूर्वम् अद्वैतमासीत् अधुना जगदभूत् इति। एवं किल, जगच्च परमात्मा च उभयमभूत्। पूर्वम् अद्वितीयं ब्रह्मैव आसीत्, अधुना तु परमात्मा च जगच्च इति द्वैतमापन्नं। पूर्वम् अद्वैतमासीत् अनन्तरं द्वैतमभूत् इति वक्तुं शक्यते यदि परमात्मा निर्विकारशीलः। किन्तु परमात्मा निर्विकारः विकारशीलो न भवति। विकारशीलो न भवति चेत् जगन्नोत्पन्नं चेत् परमात्मा अद्वितीय, इदानीमपि अद्वैत एव। इदानीमपि अद्वितीयः एव, सदा एकरूप एव, अद्वैत एव, नास्ति किञ्चित्। आत्मनः सकाशात् न किञ्चित् भिन्नम् अस्ति।
आत्मतः भिन्नं न किञ्चिदस्ति सदा अद्वैत एतत्तु इयं तु परमार्थिकदृष्ट्या उच्यते। इदं परमार्थिकदृष्ट्या उच्यते। तदेव उच्यते यद्यपि इदानीं स एव एकः, स एव एकः, तथापि। तथापि इत्युक्ते को अर्थः? व्यावहारिकदृष्ट्या। अत्र भाष्यकारेण स्पष्टं नोक्तं, साक्षात् शब्दार्थे गृहीते सति एतत् न अवगन्तुं न शक्यते। अत एव सम्प्रदायः गुरुमुखेन श्रोतव्यमिति किमर्थम् उच्यते? किमर्थं गुरुमुखः? अहम् आङ्ग्ल अनुवादं पश्यामि इति। अनुवादे शब्दार्थः दीयते, अनुवादे तत्त्वार्थः लिख्यते किम्? अत एव गुरुमुखात् अध्येतव्यम् इत्युक्ते सम्प्रदाय गुरुमुखात्, सम्प्रदायस्थ गुरुमुखात्। सम्प्रदायहीन गुरुर्न भवति। सम्प्रदायहीन गुरुः इत्युक्ते ग्रन्थं स्वयं पठित्वा अथवा अनुवादं पठित्वा अथवा यूनिवर्सिटी मध्ये पठित्वा यो पठति सः स्वयं गुरुर्भवितुं न शक्नोति। सो गुरुमुखात् इत्युक्ते अयं भेदः यो स्पष्टम् अवगच्छति। पारमार्थिकदृष्ट्या परमात्मा निर्विकारः यद्यपि शब्देन उच्यते, अनन्तरं तथापि इत्युक्ते व्यावहारिकदृष्ट्या। अविद्यादृष्टिरस्ति, जगद्दृष्टि, व्यावहारिकदृष्टि, त्रयाणां पदानाम् एक एव अर्थः। अविद्यादृष्टि, व्यावहारिकदृष्टि अथवा जगद्दृष्टि। जगद्दृष्ट्या इत्युक्ते जगदस्तीति अङ्गीकृत्य, जगदस्तीति अभ्युपगम्य, अंगीकृत्य के संस्कृते अभ्युपगम्यवादः ಅಂದರೆ ಇಟ್ಟುಕೊಂಡು ಹೇಳ್ತೀವಿ ಕನ್ನಡ ಭಾಷಾಯಾಮ್, ಅಂದರೆ ಅಸ್ಯೂಮಿಂಗ್ ಇಟ್ ವಿ ಟಾಕ್ ಅಬೌಟ್ ಇಟ್. ಅಸ್ಯೂಮಿಂಗ್ ಇಟ್ ಅಥವಾ ಇಟ್ಟುಕೊಂಡು ಹೇಳ್ತೀವಿ ಅಂದರೆ ಅಭ್ಯುಪಗಮ್ಯ ಉಚ್ಯತೆ. ಅಭ್ಯುಪಗಮ್ಯ ಅಂದರೆ ಜಗದಸ್ತೀತಿ ಅಭ್ಯುಪಗಮ್ಯ ಜಗದ್ದೃಷ್ಟ್ಯಾ ಉಚ್ಯತೆ. ಅತएव ಜಗತಃ ಅಭ್ಯುಪಗಮ एव कथं भवति? ಸ ವ್ಯಾವಹಾರಿಕದೃಷ್ಟಿ, ಅವಿದ್ಯಾದೃಷ್ಟಿ. ಅಂದರೆ ತಥಾಪಿ ಅಸ್ತಿ ವಿಶೇಷಃ, ವ್ಯಾವಹಾರಿಕದೃಷ್ಟ್ಯಾ ದೃಷ್ಟೇ ಸತಿ ವಿಶೇಷೋ ಅಸ್ತಿ. ವ್ಯಾವಹಾರಿಕದೃಷ್ಟ್ಯಾ ಇತ್ಯುಕ್ತೆ ಜಗದ್ದೃಷ್ಟ್ಯಾ ಜಗದಸ್ತೀತಿ ಅಭ್ಯುಪಗಮ್ಯ ಜಗದ್ದೃಷ್ಟ್ಯಾ ದೃಷ್ಟೇ ಸತಿ ಪುನಃ ಅವಸ್ಥಾದ್ವಯಂ ಆಪದ್ಯತೆ. ಜಗತಃ ಸೃಷ್ಟೇಃ ಪೂರ್ವಸ್ಥಿತಿಃ ಅನಂತರಸ್ಥಿತಿಃ. ಪೂರ್ವಸ್ಥಿತಿಃ ಅನಂತರಸ್ಥಿತಿಃ ಇತಿ ಸ್ಥಿತಿಭೇದಃ अवस्थाभेदः पारमार्थिकदृष्ट्या नास्ति. अवस्थाभेदः पारमार्थिकदृष्ट्या नास्ति, किन्तु व्यावहारिकदृष्ट्या अवस्थाभेदो अस्ति. पूर्वस्थितिः अव्यक्ता, सृष्टिकाले व्यक्ता. सृष्टि अव्यक्त, सृष्टिकाले सृष्टिरहितकाले, सृष्टिकाले प्रलय ಅಂದರೆ सृष्टिकालः प्रलयकालः, अव्यक्तः व्यक्तः. जगतः व्यक्तस्थितिः अव्यक्तस्थितिः, अनेन सृष्टिकालः प्रलयकालः. सृष्टिकालः प्रलयकालः, व्यक्तदृष्टिः व्यक्तः अव्यक्तः. जगतः व्यक्तस्थितिः अव्यक्तस्थितिः, सृष्टिकालः प्रलयकालः इति एतद्वयं व्यावहारिकदृष्ट्या एव भवति, पारमार्थिकदृष्ट्या नास्ति. ಅಲ್ಲವೇ? ಅವ್ಯಕ್ತ ಎನ್ನುವುದು ಸುಷುಪ್ತಿಯನ್ನು ಅವಸ್ಥೆಯಾಗಿ ತಗೊಳ್ಳುವುದು, ಅವ್ಯಕ್ತವಾಗಿ ತಗೊಳ್ಳುವುದು ವ್ಯಾವಹಾರಿಕ ದೃಷ್ಟಿಯೇ. ಅತಯೇವ ಸುಷುಪ್ತವು ಅವಿದ್ಯಾ ಅಸ್ತಿ ಅವ್ಯಕ್ತಮಸ್ತಿ ಇತಿ ಕಥನಂ ಇತಿ ವಚನಂ ವ್ಯಾವಹಾರಿಕ ದೃಷ್ಟ್ಯಾ ಇವ. ಸುಷುಪ್ತವು ಅವ್ಯಕ್ತಮಸ್ತಿ ಮಾಯಾ ಅಸ್ತಿ ಇತಿ ವಚನಂ ವ್ಯಾವಹಾರಿಕ ದೃಷ್ಟ್ಯಾ ಇವ ನ ತು ಪಾರಮಾರ್ಥಿಕ ದೃಷ್ಟ್ಯಾ. ಪಾರಮಾರ್ಥಿಕ ದೃಷ್ಟ್ಯಾ ಅವ್ಯಕ್ತಮಪಿ ನಾಸ್ತಿ. तेन किं सिद्ध्यति? पारमार्थिकदृष्ट्या अव्यक्तन्नास्ति, माया नास्ति, अविद्या नास्ति इत्युक्ते को अर्थः? पारमार्थिकदृष्ट्या व्यक्ताव्यक्तभेदो नास्ति, व्यक्ताव्यक्तभेदो नास्ति, सदा अद्वितीयं ब्रह्मैव अस्ति इत्यर्थः. तर्हि अत एव सुषुप्तिम् उभयता द्रष्टुं शक्यते. उभयथा इत्युक्ते उभयविधेन, उभयविधतया द्रष्टुं शक्यते. एकः अव्यक्तत्वेन अथवा अवस्थात्वेन, सुषुप्तिम् अव्यक्तत्वेन पश्यति, अवस्थात्वेन पश्यति. द्वितीयं च सुषुप्तिम् अनुभवदृष्ट्या पारमार्थिकदृष्ट्या पश्यति. अनुभवदृष्ट्या अथवा पारमार्थिकदृष्ट्या. अनुभवदृष्ट्या इत्युक्ते कथं? यथा सुषुप्तौ अस्मि तथा, यथा अहं सुषुप्तौ अस्मि, कथमस्मि? अद्वितीय एव अस्मि.
तत् मम दृष्ट्या, मम अद्वितीय ब्रह्मदृष्ट्या सुषुप्तिदृष्ट्या जगन्नाम नास्त्येव, तदा सुषुप्तिरपि सुषुप्तिशब्दार्होऽपि न भवति। सुषुप्तिरित्युक्ते को अर्थः? निद्रां गच्छति इति। निद्रां गच्छति इति कः निद्रां गच्छति? जाग्रत् पुरुषः निद्रां गच्छति। जाग्रत् अवस्था एव नास्ति, जाग्रत् प्रपञ्च एव नास्ति, जाग्रत् जीव एव नास्ति, कथं सा निद्रा वक्तुं शक्यते? जाग्रत् पुरुषस्य सुषुप्तिः निद्रा वक्तुं शक्यते। जाग्रत् पुरुष इत्युक्ते जीवः। जाग्रत् पुरुषस्य जाग्रत् जीवस्य सुषुप्तिः निद्रा इति वक्तुं शक्यते। निद्रा इत्युक्ते को अर्थः? अज्ञानं। निद्रा इत्युक्ते को अर्थः? इन्द्रियाणां व्यापार अभावः। इन्द्रियाणां व्यापारः यदा उपरमते सा निद्रा उच्यते। इन्द्रिय इत्युक्ते मनः अपि, मनः अपि अन्तर्भाव्य इन्द्रियाणि उच्यते। मनस्समेतम् इन्द्रियाणि उच्यन्ते। सो अत एव इन्द्रियव्यापारो नास्ति, मनसः व्यापारो नास्ति इत्युक्ते इन्द्रियमनांसि यस्य सन्ति, इन्द्रियमनांसि यस्य जीवस्य सन्ति, तस्य जीवस्य दृष्ट्या इन्द्रियव्यापारो नास्ति, मनोव्यापारो नास्ति इत्युच्यते। जीवदृष्ट्यैव उच्यते। तर्हि जीवदृष्ट्या वचनम् इत्युक्ते जाग्रद्दृष्ट्या वचनं तत्। जाग्रद्दृष्ट्यैव उच्यते अहम् इन्द्रियरहितो भवामि तदाहं नावगच्छामि इति। अहं न किञ्चित् अवगच्छामि इति को वदति? जाग्रदवस्थायां स्थित्वैव वदति। असि लौकिकदृष्ट्या पश्य, परमलौकिकदृष्ट्या निद्रां गतः, ओ अहं निद्रायां न किमपि अपश्यम्, ओ जगतः ज्ञानमेव नासीन्मे, जगतः ज्ञानमेव नासीत्, मम देहस्यापि ज्ञानं नासीत्, इन्द्रियव्यापारोऽपि नाभूत् इति कथं वक्तुं शक्नोति? जाग्रदवस्थायाम् आगत्यैव वदति। जाग्रदवस्थाम् आगत्य जाग्रति यो जीवः भवति तद् जीवरूपेण स्थित्वा तदा अज्ञानी आसम् इति वदति। किन्तु सुषुप्तिस्वरूपे अज्ञानं नाम, अज्ञानम् इत्युक्ते इन्द्रियव्यापारो नास्ति इत्युक्ते इन्द्रियाणि व्यापारः जीवः न कश्चन अस्ति, अल्लवे? तदा अद्वैतं ब्रह्मेव अस्ति। सुषुप्तिं यदा अद्वैतं ब्रह्म पश्यति सा अनुभवदृष्टिः। सुषुप्तिं यदा अज्ञानतया निद्रातया पश्यति तत् जाग्रद्दृष्टिः। सुषुप्तिम् अज्ञानतया निद्रातया पश्यति सा जाग्रद्दृष्टिः। जाग्रद्दृष्ट्यैव तत्र अहं निद्रितोऽहं न किञ्चित् अवगच्छामि, इन्द्रियाणि नासन्, मनः नासन्, इन्द्रियव्यापारः नाभूत्, मनोव्यापारः नाभूत् इति कदा वदति? इन्द्रियमनांसि अभ्युपगम्य तस्य व्यापारः नासीत् इति वदति। तत्तु व्यावहारिकदृष्ट्यैव। आदौ ई व्यावहारिकपारमार्थिकदृष्टिः यदा स्पष्टा भवति दृष्टिभेदः, तदैव वेदान्तः स्पष्टम् अवगन्तुं शक्यते। अद्वैतसिद्धान्ते अतिमुख्यविषयः व्यावहारिकपारमार्थिकदृष्टिभेदः। समयो अभूत्, अत एव अवशिष्टम् अग्रे श्वः वक्ष्यामि। प्रागुत्पत्तेः अधुना व्यावहारिकदृष्टिं गृहीत्वा पूर्वं सृष्टेः पूर्वं कथमासीत्, अधुना कथमस्ति, अनयोर् कश्चन विशेषः अस्ति इत्युच्यते। विशेषः कः इति उच्यते। को असौ विशेषः इति श्वः वक्ष्यामि। ओके, ಅಂದರೆ सृष्टेः पूर्वम् अव्यक्तस्थितौ, अनन्तरं सृष्टेरनन्तरं व्यक्तस्थितौ, व्यक्ताव्यक्तयोर्भेदः कः इति वक्तव्यं। व्यक्ताव्यक्तयोः भेदः व्यावहारिकदृष्ट्या एव उच्यते। जगदभ्युपगम्य तद्दृष्ट्या उच्यते। कोऽयं भेदः इति उच्यते। द्रक्ष्यामः श्वः। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम तत्सत्।